श्रीपरमात्मने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तन्तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यं उवाच मधुसूदनः श्रीभगवानुवाच कश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्ठमस्वर्ग्यम् अकीर्तिकरमर्जुन मास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदयदौर्बल्यं त्यक्तो वित्तिष्ठपरन्तप अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजाहारिसूदन गुरून हत्वा हि महानुभावान् श्रेयो भोक्तुं भक्ष्यमपीह लोके फत्त्वार्थकामांस्तु गुरूनि हैव भुञ्जीय रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः याने वहत्वा न जीविषामः जी तेऽवस्थिताः प्रमुखे धात्तराष्ट्राः कार्पण्यतो दोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः इच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शादिमां त्वां प्रपन्नम् न हि प्रपश्यामि ममानुब्याद् मा यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपन्न वृद्धं राज्यं सुराणामपि चातिचाधिपत्यं संजे उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप नयोत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच हृषिकेशः प्रहसन्निव भारत तेनयोरुभयोर्मध्ये विषीधन्तमिदं वचः श्रीभगवानुवाच अशोच्यान् अन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गताशूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं

आगमापायिनो नित्याः सां स्थितिक्षस्वभारत यं हि नः व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते विध्यते भावः नाभावो विध्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदन्ततं विनाशिनव्ययः स्यास्य न कश्चित्कर्तुमर्हति अन्तवन्त इमे देहाः नित्यस्योक्ता शरीरिणः अनाशिनोप्रमेयस्य तस्माद्युध्यस्वभारत एनं वेत्ति हन्तारं यश्चैनं मन्यते हतं उभौतौ न विजानीतः नाया नजायते न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे विनाशिनं नित्यं यये न कथं स पुरुषः पार्थ अङ्घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देही नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेधयन्त्यापः न शोषयति मारुतः अच्छेद्योयमदाह्योऽयं अक्लेध्यो शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि यातस्य हि ध्रुवो मृत्युः ध्रुवं मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत वदति तथैव चान्यः आश्चर्यवत् चैनमन्यः शृणोति श्रुत्वाप्येनं वेदन चैव कश्चेत् देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्माद्धि युद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छयाच्चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ धर्म्यं सङ्ग्रामं न करिष्यसि तथा स्वधर्मं कीर्तिं हित्वा पापमवाप्स्यसि अकीर्तिञ्चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिः मरणाधधिरिच्यते भयाद्धृणादुपरत मन्यन् मन् मन्स्यन्ते त्वां महारथाः येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् प्रदिश्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं तथो दुःखस्तरं नु किं हतो वा प्राप्स्यसि स्वर्गम् जित्वा वा भोक्षसेमहि तस्मादुत्तिष्ट कौन्तेय युद्धाय कृतनिश्चयः सुखदुखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवम पापमवाप्सयसि एशाते विहिता सांख्य बुद्धिर्योगे त्वि माम बुद्ध्या युक्तो यथा पार्थ कर्म बंधम प्रहासी नेहाक्रमनाशोस्ती प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य कायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशा काह्यनन्त्याश्च बुद्ध्यो विवससायिनां यामि मां पुष्पितां वाचन प्रवदन्त्यपिपश्रितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपराः जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां कयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदाः स्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्बूः मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिध्य सिद्ध्यसिद्ध्योः समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्विच्य कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मभन्धविनिर्मुक्ताः पदं गच्छन्त्या नामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुत श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समादिस्थस्य केशव स्थितधी किं प्रभाशेत किमासेत किं श्री भगवानुवाच प्रजहाति यदा कामान् सर्वां पार्थ मनोगतान आत्मन््येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्छयेते दुखेश्वनुद्विग्नमनाः सुखेषुविगतस्पृहः पीतरागभयक्रोधः दधीर्मुनिरुच्यते यः सर्वत्रा नभिस्नेहः तत्त शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जरसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्यितः इन्द्रियाणि प्रमाधीनि इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः प्रस तानि सर्वाणि संयम्य युक्त आसीत मत् वशे यसेन्द्रि तर प्रज्ञा प्रतिष्ठिता ध्यात विषयान्पुस संगस्तेषपजाते संगात्जाते काम का क्रोधोजा क्रोधात् भवति सम्मोहः सम्मोहात् स्मृति स्मृतिभ्रंशात् है बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरप्योप्यजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिबाम्भसि तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां जागर्ति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणमचलप्रतिष्ठं समुद्रपापः प्रविशन्ति यद्वत् तद्वत् प्रविशन्ति सर्वे सशान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः सशान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति ओ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः हरिः ओम्